देव्युवाच देवदेव महादेव त्रिकालज्ञमहेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तरशतं लक्ष्म्या श्रोतुमिच्छामि तत्त्वतः। ईश्वर उवाच देवी साधु महाभाग्ये महाभाग्यप्रदायकं सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यशमनं स्तवनात् भुक्तिमुक्तिदं राजवश्यकरं दिव्यं गुह्यात् परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदम् पद्मादीनां रान्तानां गिरीणां नित्यदायकं समस्तदेव संसेव्यमनिमाद्यष्टसिद्धिदम् किमत्र बहुनोक्तेन देवी प्रत्यक्षदायकं तव प्रीत्या च वक्ष्यामि समाहितमना शृणु। अष्टोत्तरशतस्याश्च महालक्ष्मीस्तु देवता क्लीं बीजबलमुच्चित्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास सा इत्यादि प्रकीर्तितः। ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्यामभयप्रदां मणिकनैर्नानाविधे भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिस्सेवितां पार्श्वे पङ्कजसङ्ख्यपद्मनिर्विरयुक्तां सदा शक्तिभिः सरसजनयने सरोजस्ते धवलदलाङ्कुशचन्द्रमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरप्रसीदमह्यम्। ॐ प्रकृतं विकृतं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं गुरविं नमामि परमात्मिकां वाचां रत्नालयां पद्मां सुखीं स्वाहां स्वदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च तिथिं देवतां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिमनकां हरिवल्लभां अशोकाममृतां देवतां लोकशोकविनाशिनीं नमामि जन्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्मास्तां पद्माक्षीं पद्मसुन्दरीं पद्मोत्तमां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादात्मीं तपां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां दुःशीतलाम् आह्लादजननीं पुष्टिं शिवां शुभकरीं सतीं विमलां स्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं दान्तं शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनलियां वरारोहां तेजस्वरीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं त्रैणसौम्यां सुप्रदां सर्वेष्वगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यदंशिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाखिलद्वैवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षि श्रीविष्णुत्कमलवासिनी विश्वमातः क्षीरोदये कमलकोमलकल्पगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। त्रिकालं यो जपेत् विद्वान् सन्माशं जितेन्द्रियः दारिद्र्यं सर्वं कृत्वा सर्वमाप्नोच्च यत्नतः देवी नाम सहस्रेषु पुण्यमष्टोत्तरं शतं ज्ञानश्रियमवाप्नोति कोटिजन्मदरिद्रतः भृगुवारे शतं धीमान् पठेत् त्वत्परमार्थकम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूतले दारिद्र्यमोचनं नाम स्तोत्रम् अम्बापरं शतं ज्ञानश्रियमवाप्नोति कोटिजन्मदरिद्रतः भूत्वा विभ्रान् भोगानस्य सायुज्यमाप्नुयात् प्रातःकाले पठे नित्यं सर्वदुःखोपशान्तये पठन्तु चिन्तये देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्म्याष्टोत्तरशतनामस्तोत्रम्।